नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। तमिळ्नाडुराज्ये करूर् नगरपालिकायां समापन्ने तमिळग वेट्रिकळगं महासम्मेलने 40 निरपराधिनां मरणपश्चात्तले TVK राज्याध्यक्षं चलच्चित्रतारं च विजय महोदयं विरुध्य व्यवहारम् अकृत्वा तमिळ्नाडु सर्वकारः। एषः विषयः मद्रास् उच्चन्यायालये तमिळ्नाडु सर्वकारः उन्नयिष्यति। यदि न्यायालयनिर्णयः अस्ति चेत् विजयमहोदयं विरुध्य तमिळ्नाडु सर्वकारः आगस्कारिकत्वं करिष्यति। तथापि TVK राज्यस्तरीयकार्यदर्शी उपकार्यदर्शी कलूर् जिल्ला सेक्रेटरी करूर् जिल्ला कार्यदर्शी प्रभृतीनां नामभिः मनपूर्वं विना नरहत्याश्रमे रक्षपुरुषाः आगस्कारिकत्वं निर्णीतवन्तः। दुरन्तात् परं राज्यपर्यटनं स्थगित्वा विजयमहोदयः चेन्नै वसत्यामेव उषितवान् अस्ति। कोयम्बत्तूर् नीलगिरिमण्डलयोः 31 केन्द्रेषु एव पर्यटनपद्धतिः। दुरन्तपश्चात्तले गूढालोचना अस्तीति वादम् उन्नय्य TVK संघः न्यायालये दत्ता अपेक्षा परिगणनायाम् एव। मृतानाम् आश्रितेषु एकैकं प्रति 20 लक्षरूप्यकाणि प्रदातुं विजयमहोदयः निश्चिकाय च। प्रधानमन्त्रिणः श्री नरेन्द्रमोदी महोदयस्य 75तम जन्मदिनम् आघोषपूर्वं भाजपा संघः NDA प्रशासनराज्यानि च आचरन् बृहत् विकासपद्धतिं स्वास्थ्यसेवामेखलाश्च आविष्कृत्य एव आघोषः। भाजपा संघस्य नेतृत्वे राज्यव्यापके संवत्स्यमानानि शुचीकरणसेवनकर्माणि ऑक्टोबर् मासस्य 2 दिनं यावत् अनुवर्तिष्यन्ते। ऑक्टोबर् मासस्य 2 दिनं यावत् 1 लक्षं स्वास्थ्यशिबिराणि आरभ्य रोगिणां कृते औषधपरिशोधना औषधानि च निःशुल्कं वितरन्ति। धन्यवादः।